వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయా కృతే సర్వేభ్యః ఆదౌ స్వాగతం వ్యాహరామి. అహం ఎస్ఎల్పి ఆంజనేయ శర్మ. అద్య గౌణముఖ్యయోః ముఖ్యే కార్యసంప్రత్యయః ఇతి పరిభాషాయాః ద్వితీయ భాగం అధ్యాపయామి. ఇతః ప్రాక్తనె పాఠే అర్థాత్ గౌణముఖ్య పరిభాషాయాః ప్రథమ పాఠే గౌణార్థః కః, ముఖ్యార్థః కః, గౌణముఖ్య పరిభాషాయాః ఉదాహరణం కిం, ప్రత్యుదాహరణం కిం, గౌణముఖ్య పరిభాషా ప్రాతిపదిక కార్యే ఏవ ప్రవర్తతే న పదకార్యే, కిం నామ పదకార్యత్వం, కిం నామ ప్రాతిపదిక కార్యత్వం, నిపాతోద్దేశ్యక కార్యం ప్రౌఢ్య సంజ్ఞారూపం కార్యం పదకార్యం వా ప్రాతిపదిక కార్యం వా ఇత్యాదయః అంశాః పూర్వం అధ్యాపితాః. అద్య అన్యే కేచన అంశాః అధ్యాప్యంతే. తత్ర ఆదౌ పాఠ్యాంశస్య ముఖ్యాః అంశాః. ప్రథమతః గౌణార్థత్వ ముఖ్యార్థత్వ విషయే కించిద్ విశేష జ్ఞానాయ తద్బోధక వృత్తి విషయేపి కించిత్ జ్ఞాస్యామః. అత్ర పరిభాషాయాం గౌణపదేన గౌణలాక్షణిక మాత్రస్య గ్రహణం తస్య ప్రయోజనంచ. గౌణముఖ్య పరిభాషాయాః పదకార్య విషయత్వేపి అగ్నిసోమౌ మాణవకౌ ఇత్యస్య సాధనం, అగ్నిసోమౌ మాణవకౌ ఇత్యస్య సాధనం, శంకాపూర్వకం అస్యాః పదకార్యమాత్ర విషయత్వ సాధనం, అభివ్యక్త పదార్థాయే ఇతి శ్లోకోపి ఏతత్ పరిభాషా అర్థ అనువాదక ఏవ గౌణముఖ్యన్యాయస్య ప్రాతిపదిక కార్య విషయకత్వం మునిత్రయ సమ్మతం ఇత్యాదయః అంశాః అత్ర సంతి. ఉపోద్ఘాతః. తత్ర గౌణముఖ్య పరిభాషా విషయే ఏతావత్ పర్యంతం కేచన విషయాః అస్మాభిః సోదాహరణం సప్రమాణం చ జ్ఞాతాః. గౌణముఖ్య పరిభాషాయాం గౌణపదార్థః కః, ముఖ్యపదార్థః కః ఇతి, పరిభాషాయాః ఉదాహరణం కిం, ప్రత్యుదాహరణం కిం ఇతి, గౌణముఖ్య పరిభాషా పదకార్యే ఏవ ప్రవర్తతే నతు ప్రాతిపదిక కార్యే ఇతి, ప్రాతిపదిక కార్యం కిం, పదకార్యం కిం, నిపాతోద్దేశ్యక కార్యం ప్రాతిపదిక కార్యం వా పదకార్యం వా ఇత్యాదయో విషయాః అస్మాభిః జ్ఞాతాః. ఏతత్ పరిభాషా విషయే ఏవ అన్యానపి కాంశ్చన విషయాన్ అద్య పాఠే జ్ఞాస్యామః. ప్రథమతః గౌణార్థత్వ ముఖ్యార్థత్వ విషయే కించిత్ విశేష జ్ఞానాయ తద్బోధక వృత్తి విషయేపి కించిత్ జ్ఞాస్యామః. సర్వేష్వపి శాస్త్రేషు శబ్దః ద్విధః, అర్థోపి ద్విధః, శబ్దార్థయో సంబంధరూపా వృత్తిశ్చ ద్వేధ ఇతి స్వీకృతమస్తి. ఇదం సామాన్యతః అలంకారశాస్త్రాదిషు అన్యథాప్యస్తి. అన్యోపి వ్యాపారః, అన్యోపి శబ్దః, అన్యోప్యర్థః అస్తి, తత్ ఇదానీం అప్రస్తుతం. ప్రకృతే యః శబ్దః ప్రసిద్ధం అర్థం బోధయతి సః శబ్దః వాచక శబ్దః ఇతి, అభిధాయక శబ్దః ఇతి, శక్త శబ్దః ఇతి ఇత్యాది రూపేణ వ్యవహ్రియతే. తద్బోధ్యః అర్థః వాచ్యః ఇతి, అభిధేయః ఇతి, శక్యః ఇతి ఇత్యాది పదైః వ్యవహ్రియతే. ఏవం సయేవ శబ్దః యది ముఖ్యార్థ అన్వయ అనుపపత్య సమభివ్యాహృత పదార్థేన సహ అన్వయోపయోగినం ముఖ్యార్థ అతిరిక్తం అన్యం అర్థం
यदि बोधयति सः एव शब्दः लक्षकः शब्दः इति लाक्षणिक शब्दः इति व्यवह्रियते तेन बोध्यः अर्थः लक्ष्यार्थः अमुख्यार्थः इति च व्यवह्रियते तत्र शब्दार्थयोः संबंधरूपः व्यापारः अथवा वृत्तिः सापि द्वेधा इत्युक्तं खलु तत्र शब्दः येन व्यापारेण प्रसिद्धमर्थं बोधयति सः अभिधा व्यापारः इति मुख्य व्यापारः इति एवं रूपेण व्यवह्रियते यदि शब्दः ये शब्दः येन व्यापारेण अप्रसिद्धं मुख्यार्थसंबंधिनम् अर्थं बोधयति सः व्यापारः लक्षणव्यापारः इति अमुख्यव्यापारः इति व्यवह्रियते इदानीं शब्दस्य अर्थस्य च मध्ये कश्चन संबंधः वर्तते इति अवश्यं अंगीकृतं यदा लक्षकशब्दः लक्ष्यम् अर्थं बोधयति लक्ष्यत्वेन अभिमता अर्थस्य वाच्यार्थस्य च कश्चन संबंधः अपेक्षितः तथा सत्येव शब्दः द्वितीय अन्यमर्थं बोधयितुं प्रभवति यदि संबंधं विना अपि शब्दः अर्थं बोधयेत् तदा यस्मात् कस्माच्चिदपि शब्दात् यः कोऽपि अर्थः प्रतीयेत तथा अनुभवः नास्ति अतः न केवलं लक्षकस्थले वाचकस्थले लक्षकस्थले सर्वत्रापि शब्दार्थयोः संबंधः अपेक्षितः लक्षकशब्दस्य पूर्वं यः वाच्यार्थः अस्ति तस्य लक्ष्यत्वेन अभिमतार्थस्य च संबंधः यदि सादृश्यरूपसंबंधः तदा सा वृत्तिः संबंधात्मिका वृत्तिः गौणी वृत्तिः इति व्यवह्रियते गौणी वृत्तिः इति व्यवह्रियते तदा तु शब्दः गौणशब्दः तया वृत्त्या बोध्यः अर्थः गौणार्थः इति व्यवह्रियते यथा वाचकशब्दस्थले सिंहो मानवकः अग्निर्मानवकः इत्यादौ सिंहशब्दः प्रसिद्धमर्थं बोधयति इति प्रसिद्धं मृगविशेषं बोधयति इति सः वाचकः यदा तु अप्रसिद्धं सिंहसदृशमानवकार्थं बोधयति तदा तु लक्षकशब्दः इदानीं सिंहशब्दः यदा स्वशक्यसंबंधिनम् अन्यं मानवकं बोधयति तदा स्वशक्यार्थस्य लक्ष्यस्य मानवकस्य च संबंधः गुणसादृश्यरूपसंबंधः अर्थात् सिंहशब्दः स्वनिष्ठ शौर्य धैर्यादि गुणसदृश गुणवत्तारूप सादृश्येन स्वसदृशं मानवकं बोधयति तदा सिंहशब्दः गौणः इत्युच्यते यदि लक्षक एव शब्दः सः परन्तु गौणः इत्युच्यते गुणसादृश्यमूलकत्वात् यदि तयो शब्दार्थयोः संबंधः सादृश्यातिरिक्तः संबंधः भवति तदा सा शुद्धलक्षणा इत्युच्यते सिंहो गौणस्थले तु गौणीलक्षणा इत्युच्यते यदि सादृश्यातिरिक्तसंबंधः तदा शब्द सा लक्षणा शुद्धालक्षणा इत्युच्यते तेन बोध्योऽर्थः केवलं लक्ष्यार्थः इत्युच्यते सामान्यतः गौणः इति नोच्यते सः लक्ष्यार्थः इत्युच्यते तथा च इदानीं किं पर्यवसितम् इत्युक्ते लक्ष अमुख्यया वृत्त्या बोध्यार्थोऽपि कदाचित् शुद्धलक्षणया बोध्यते शुद्धसंबन्धं
आधारीकृत्य लक्षणया बोध्यते इति लक्ष्यः इति गुणसादृश्यमूलकतया यदि लक्षण अन्यार्थं बोधयति तदा अर्थः गौणः इति उच्यते इति सिद्धं तथा च शब्दः वाचकः लक्षकः गौणः इति अर्थः वाच्यः लक्ष्यः गौणः इति च यद्यपि त्रेधा दृश्यते तथापि गौणः शब्दः लक्षकशब्दे एव अन्तर्भूतः गौणार्थः लक्ष्ये एव अन्तर्भूतः इति वैयाकरणानां स्थितिः नेक्स्ट् प्रकृते गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति परिभाषया किं बोध्यते व्याकरणशास्त्रविहितं कार्यं गौणे न प्रवर्तते किन्तु मुख्ये एव प्रवर्तते इत्युक्तं तत्र गौणपदेन गौणलाक्षणिकस्यैव ग्रहणं न तु शुद्धलाक्षणिकस्य इति व्याख्यातृभिः उच्यते तत्र फलम् अपि अस्ति किमित्युक्ते सर्वत्र अग्निकलिभ्यान् ढग् वक्तव्यः इति वार्तिकमस्ति तत्र अग्निशब्देन अग्निशब्दात् ढग् प्रत्यये आग्नेयं हविः अग्निः देवता अस्य आग्नेयं हविः इति भवति तत्र अग्निशब्देन प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया अग्निशब्दप्रकृतिकलिङ्गबोधकप्रत्ययविशिष्टस्यापि ग्रहणं भवति अथ च आग्नेयीशब्दस्य अपि ग्रहणं भवति इति बोध्यते तथा च आग्नेयीशब्दे अग्निशब्दत्वम् अतिदिश्यते इत्यर्थः तत्र अग्निशब्दः दाम्पत्यरूपसम्बन्धेन अग्निसम्बन्धिन्यां स्त्रियां प्रवर्तते तदा पुंयोगादाख्यायाम् इति सूत्रेण नीष् भवति अनन्तरं वृषाकप्यग्निकुसितकुसितानाम् उदात्तः सूत्रेण अग्निशब्दे इकारस्य ऐकारः आयादेशः इत्यादिकं भवति आग्नेयी इति भवति तथा च अग्निशब्देन आग्नेयीशब्दस्यापि ग्रहणं भवति तत्र इदानीम् अग्निशब्दः गौणलाक्षणिको न किन्तु शुद्धलाक्षणिकः कुतः अग्निशब्दः दाम्पत्यरूपसम्बन्धेन न तु सादृश्यसम्बन्धेन स्वसम्बन्धिनीं स्त्रियं बोधयति इति कृत्वा स्त्रीबोधनवेलायाम् अग्निशब्दः शुद्धलाक्षणिक एव भवति न तु गौणलाक्षणिकः अतः अत्र एतादृश आग्नेयीशब्दात् अग्निशब्द स्वरूपात् शुद्धलाक्षणिकात् ढक्प्रत्ययवारणं न भवति गौणमुख्यपरिभाषया ततश्च तत्र आग्नेयी देवता अस्य इत्यर्थेपि आग्नेयीशब्दादपि सर्वत्राग्निकलिभ्यान् ढग् वक्तव्यः इति वार्तिकेन ढक्प्रत्ययो भवति इति भैरवीव्याख्याता अत्र वदति अतः गौणमुख्यपरिभाषायां गौणपदेन गौणलाक्षणिकस्यैव ग्रहणं न तु शुद्धलाक्षणिकस्य इति एतद् अंशबोधनाय पूर्वं शब्दः द्विविधः अर्थोऽपि द्विविधः वृत्तिः द्विविधा इत्याद्यंशाः अत्र उपन्यस्ताः गौणमुख्यपरिभाषायाः पदकार्यविषयत्वेपि अग्निशोमौ माणवकौ इत्यस्य साधनम् तत्र पूर्वपाठे अस्माभिः ज्ञातं गौणमुख्यपरिभाषायाः पदकार्यविषयत्वेपि अग्निशोमौ माणवकौ इत्यस्य साधनम् पूर्वपाठे अस्माभिः ज्ञातं गौणमुख्यपरिभाषा पदकार्ये एव प्रवर्तते न तु प्रातिपदिककार्ये इति पदकार्यं नाम किं विशिष्य अर्थोपस्थापकं
विशिष्टरूपं यत्र सूत्रे निर्दिष्टं तत्सूत्रविहितं कार्यं पदकार्यं तादृशपदकार्ये एव गौणमुख्यपरिभाषा प्रवर्तते इति पूर्वमुक्तं यदि तत् तथैव स्वीक्रियेत तदा अग्निशोमौ माणवकौ इति रूपं न सिध्यति इति शंका जायते कथमिति चेत् ईदग्ने सोमवरुणयोः अग्नेस्तुत् स्तोमसोमाः इति सूत्रे च अग्नि सोमशब्दयोः विशिष्य साक्षात् उपादानमस्ति तौ च शब्दौ विशिष्य अर्थोपस्थापकौ आनुपूर्वी विशेष विशिष्टौ च वर्तते अतः तादृश विशिष्यार्थोपस्थापकं विशिष्टरूपं यत्र सूत्रे निर्दिष्टं तत्सूत्रविहितं कार्यं पदकार्यं इत्युक्ते ईदग्ने सोमवर्णयोः सूत्रेण विहित ईत्वम् अग्नेः स्तुत् स्तोमसोमाः इति सूत्रविहितं षत्वञ्च पदकार्यमेव भवति तत्र अग्नेः इति पदस्य सोम इति पदस्य च विशिष्य उपादानात् तथा च अग्निश्च सोमश्च इति द्वन्द्वे अग्नि सोम इति स्थिते ईदग्ने सोमवर्णयोः सूत्रेण अग्निशब्दस्य ईकारादेशे अग्निसोम इति जाते अग्नेस्तुत् स्तोमसोमाः इति सूत्रेण सोमशब्दे सकारस्य षत्वे अग्निशोमौ माणवकौ इति प्रयोगः साधु भवति तथा च ईदग्ने सोमवर्णयोः अग्नेस्तु स्तोमसोमाः इति सूत्रविहिते ईत्वशत्वे पदकार्ये ईदग्ने सोमवर्णयोः अग्नेः स्तुत् स्तोमसोमाः इति सूत्रविहिते ईत्वशत्वे पदकार्ये एव अपि च अत्र अग्निशोमशब्दः गौणलाक्षणिकः इति च स्पष्टम् यतोहि अग्निशोमौ माणवकौ इत्युक्ते अग्निशोमशब्दार्थस्य माणवशब्दार्थेन साकम् अभेदान्वयः न सम्भवति अतः गुणसादृश्यात् लक्षणया अग्निशोमशब्दः अग्निशोमसदृशमाणवकौ बोधयति अतः अयं गौणलाक्षणिकः इत्यपि सिद्धमेव अतश्च अस्य पदस्य गौणलाक्षणिकत्वात् अत्र पदकार्यत्व ईत्वशत्वयोः पदकार्यत्वाच्च कथम् अग्निशोमौ इति रूपसिद्धिः अग्निसोमौ इति खलु भवितव्यम् इति शङ्का अत्र इदं समाधानं तत्र प्रथमतः अग्निः देवता सोमश्च देवता अग्निश्च सोमश्च इति देवतावाचकयोः अग्निसोमशब्दयोः द्वन्द्वसमासो भवति इदानीम् अग्निसोमशब्दौ मुख्यार्थावेव तत्र मुख्यार्थत्वात् ईद द्वन्द्वसमासानन्तरम् अग्निशब्दस्य ईत्वं सोमशब्दस्य षत्वञ्च भवति इदानीं गौणत्वं नास्ति इति कृत्वा गौणमुख्यपरिभाषा इदानीं न प्रवर्तते अनन्तरम् अग्निशोमौ माणवकौ इति यदा जातं तदा माणवकशब्दसम्बन्धात् अग्निशोमशब्दः गौणलाक्षणिकः इति प्रतीतिर्भवति तदानीम् अन्तरङ्गत्वात् पूर्वमेव प्रवृत्तयोः ईत्वशत्वयोः पश्चात् जाता गौणत्वप्रतीतिः निवर्तिका भवितुं नार्हति अतः अग्निसोमशब्दयोः मुख्यार्थकयोः द्वन्द्वं कृत्वा ईत्वशत्वे च कृत्वा अनन्तरं माणवकशब्दसम्बन्धेन अग्निशोमौ माणवकौ इति यदा प्रयुज्यते तदा गौणमुख्यपरिभाषया ईत्वशत्ववारणं न भवति अतः अग्निशोमौ माणवकौ इति प्रयोगः साध्वेव इति
न कोऽपि दोषः इति अत्र समाधानस्य आशयः। इदानीं शङ्का जायते, यदि अग्निशोमौ माणवकौ इति प्रयोगः साधुः इति निरूप्यते तदा अग्निशोमौ माणवकौ इति प्रयोगः असाधुः स्यात् इति शङ्का जायते। तत्र भवतु अग्निशोमौ इत्येव साधु, अग्निशोमौ इति तु असाधु इति वदामः इति चेत् तथा वक्तुं न शक्यते। अग्नेः स्तुत् स्तोमसोमाः इति सूत्रे भाष्ये वार्तिककार भाष्यकाराभ्याम् अयं शब्दः साधुत्वेन प्रयुक्तः वर्तते। तत्र सन्दर्भः एवम्, अग्नेः स्तुत् स्तोमसोमाः इति एवं यदि न्यासः क्रियेत, अग्निसोमौ इत्यत्रापि षत्वं प्राप्नोति। अतः तत्र अग्नेर्दीर्घात् सोमस्य इति वचनं कर्तव्यम् इति वार्तिककारेण उक्तम्। अर्थात् दीर्घान्तात् अग्निशब्दात् परस्य सोमशब्दस्य सकारस्य षकारादेशो भवति, तथा च अग्निशोमौ इत्यत्रैव षत्वं भवति। यत्र अग्निशब्दः दीर्घान्तो नास्ति अग्निसोमौ इत्यत्र, तत्र षत्वं न भवति इति तद्वार्तिककारस्य आशयः। परन्तु तत्र भाष्यकारेण उक्तं, तत्र हि वक्तव्यं न वक्तव्यं, गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति तत्र समाधानमुक्तम्। तथा च गौणमुख्यपरिभाषया अत्र ईत्वषत्वयोः वारणं भवति, प्रधानतया षत्वस्य वारणं भवति। अतः तदर्थम् अग्नेर्दीर्घात् सोमस्य इति वार्तिकं न कर्तव्यम् इति उक्तम्। अतश्च एतद् भाष्यात् किं ज्ञायते, अग्निसोमौ इति ईत्वषत्वरहितं रूपमपि साधु इति ज्ञायते। तथा च अग्निसोमौ इति असाधु इति तु वक्तुं न शक्यते। परन्तु पूर्वोक्तरीत्या अग्निशोमौ इत्यस्य साधुत्वकथनात् अग्निसोमौ इत्यस्य असाधुत्वं प्राप्नोति इति शङ्का जायते। अत्र इदं समाधानम्। तत्र पूर्वमेव द्वन्द्वसमासात् प्राक् अग्निशब्दः गुणसादृश्येन कस्मिंश्चित् माणवके प्रयुक्तः अथवा कस्यचित् माणवकस्य नाम अग्निः इति, इत्युक्ते अग्निरिति सदृशलाक्षणिको वा अप्रसिद्धसंज्ञा वा। एवं सोमशब्दोऽपि, सोमशब्दो कस्यचित् सोम इति नाम अथवा सोमसदृशः अयं, तेन अग्निश्च सोमश्च इति सदृशलाक्षणिकयोः अग्निसोमशब्दयोः अथवा अप्रसिद्ध व्यक्तिबोधकयोः अप्रसिद्धसंज्ञारूपयोः अग्निसोमशब्दयोर्वा द्वन्द्वे कृते, इदानीम् अग्निसोमशब्दः गौणलाक्षणिकः वर्तते, अप्रसिद्धसंज्ञारूपो वा वर्तते इति कृत्वा अत्र ईदग्नेः सोमवर्णयोः इति सूत्रेण ईत्वं वा, अनन्तरम् अग्नेः स्तुत् स्तोमसोमाः इति सूत्रेण षत्वं वा न भवति। यतोहि द्वन्द्वसमासकरणकाले एव अग्निसोमशब्दयोः गौणार्थत्वप्रतीतिः अस्ति इति कृत्वा इदानीं गौणमुख्यपरिभाषा अत्र प्रवर्तते। गौणमुख्यपरिभाषया अत्र ईत्वषत्वयोः वारणं भवति, अतश्च अग्निसोमौ इति रूपं साध्वेव इति एवं समाधानं वक्तुं शक्यते। इदानीं तथा अग्निशोमौ अग्निसोमौ इति उभयोः साधुत्वं भवति वा इति चेत्, उभयोरपि साधुत्वं स्वीकार्यमेव उभयविधप्रयोगदर्शनात्। भाष्ये उभयविधप्रयोगदर्शनात् क्वचित् द्वन्द्वसमासकरणानन्तरं गौणार्थत्वविवक्षा, क्वचित् गौणार्थत्वविवक्षा अनन्तरं द्वन्द्वसमासकरणम् इति
కల్పనా స్వీకరణీయ యతోహి స్థితస్య గతిశ్చింతనీయ ఇతి ఖలు న్యాయ శాస్త్రంచ శిష్ట ప్రయుక్తానాం అన్వాఖ్యాయకమేవ నతు నూతనతయా కిమపి కిమపి నూతనం శబ్దం నైవ సంపాదయతి అతః ఏవ స్థితస్య గతిశ్చింతనీయ ఇతి న్యాయమనుసృత్య ఉభయవిధ వివక్షాపి అత్ర స్వీకార్య తేన ఉభయోరపి అగ్నిశోమౌ అగ్నిసోమౌ ఇతి ఉభయోరపి సాధుత్వం సిద్ధ్యతి ఏవం ద్వేధా వివక్షాయాం ఏతద్ భాష్యమేవ ఇత్యుక్తే అగ్నే స్తుత్ స్తోమ సోమాః ఇతి సూత్రస్థ భాష్యమేవ తత్ర ప్రమాణం ఇతి అస్మాభిః జ్ఞాతవ్యం. ఇతః ప్రాక్ పాఠే గౌణముఖ్య పరిభాష పదకార్యమాత్రే ప్రవర్తతే నదు ప్రాతిపదిక కార్యే ఇచ్చుక్తం. ఇదానీం తత్ర కాచిద శంకా ఉత్థితా భవతి, తాదృశ శంకా సమాధానపూర్వకం పరిభాషాయాః పద కార్యమాత్ర విషయత్వం సాధ్యతే అధునా. తత్ర శాస్త్రే పదసంస్కారపక్షః వాక్యసంస్కారపక్షశ్చ ఇతి ద్వౌ పక్షౌ స్తః. తత్ర పదం సంస్కార్యత్వేన స్వీకృత్య యది వ్యాకరణశాస్త్రీయ కార్యాణి ప్రవర్తయామః తదా సహ పదసంస్కారపక్షః ఇచ్యతే. యది వాక్యం సంస్కార్యత్వేన స్వీకృత్య తత్ర చ పదానాం సంస్కారం యది సాధయామః తదా వాక్యసంస్కారపక్షః ఇచ్యతే. యథా రామః ఇతి పదం సాధనీయం ఇతి కృత్వా తత్ర రామాసు ఇతి నిష్పాద్య తత్ర రుత్వ విసర్గాదికం కృత్వా రామః ఇతి పదం సంపాద్యతే. అనంతరం ఆగచ్చతి ఇతి పదం చ పృథక్ సంస్క్రియతే. తయోః అభిసంబంధే రామో గచ్చతి ఇత్యాది భవతి. అయం పదసంస్కారపక్షః ఇచ్యుచ్యతే. వృద్ధిరాదైచిత సూత్రభాష్యే అయం పక్షః సూచితః. సంస్కృత్య సంస్కృత్య పదాన్యుత్సృజ్యంతే, తేషాం యథేష్టమభిసంబంధో భవతి. ఆహారపాత్రం పాత్రమాహర ఇతి. ఏతద్రీత్యా శ్రేణే సహ పదసంస్కారపక్షః ఇచ్యుచ్యతే. ఇదానీం వాక్యం ఏకం సంస్కార్యత్వేన స్వీకృత్య యది వ్యాకరణసూత్రాణి ప్రవర్చ్యంతే తదా వాక్యసంస్కారపక్షః. ఇదానీం శివో వంద్యః, ఇదానీ స్వాదిసంధి ప్రకరణం సర్వమపి ప్రాయశః తాదృశమేవ భవతి. శివో వంద్యః ఇతి వాక్యం సంస్కార్యత్వేన స్వీకృత్య తత్ర శివస్ వంద్యస్ ఇతి విభాగం కృత్వా తత్ర ఋత్వం ఋత్వం కృత్వా శివర్ వంద్యః ఇతి సంపాద్య. అనంతరం హసిచ ఇతి సూత్రేణ ఉత్వం క్రియతే. శివో వంద్యః ఇతి రూపం సంపాద్యతే. రూపం నామ వాక్యాత్మకం రూపం. యది కేవలం పదసంస్కారపక్షః స్యాత్, పూర్వం శివః ఇతి పదం నిష్పన్నం, వంద్యః ఇతి పదం చ పృథక్ పృథక్ నిష్పన్నం, తత్ర శివః వంద్యః ఇత్యేవ భవతి. శివో వంద్యః ఇతి సాధయితుమేవ న శక్యతే. తత్ర హసిపరే పూర్వం రోహ అభావాత్. అతః ఏతాదృశ ప్రమాణాన్ని దృష్ట్వా అస్మాభిః వాక్యసంస్కారపక్షః అపి అత్ర అస్తి ఇతి అంగీక్రియతే. పరంతు ఉభయోః పక్షయోః వాక్యసంస్కారపక్ష ఏవ ముఖ్యః పక్షః, యతో హి వాక్యస్యైవ లోకే అర్థబోధనాయ ప్రయుజ్యమానత్వాత్. తస్మిన్ పక్షే గౌర్వాహీకః పఠతి, గాం వాహీకం పాఠయ ఇతి వాక్యం యదా సంస్క్రియతే తదా గోః పఠనకర్తృత్వం అథవా పాఠనకర్మత్వం వా పూర్వం నిర్ధార్యం. తదా ఏవ కర్మణి ద్వితీయా ఇది సూత్రేణ ద్వితీయా విభక్తిః, అనంతరం కార్యాణి చ భవంతి. ఇదానీం ద్వితీయా విభక్తికరణాత్ ప్రాగేవ కర్మత్వ కర్తృత్వ నిర్ధారణాయ గో
ప్రాతిపదికార్థస్య పఠన కర్తృత్వం పాఠన కర్మత్వం చ యదా అస్మాభి స్వీక్రియతే తదా తత్ర అన్వయ యోగ్యత నాస్తి. ముఖ్య గౌహు పఠనకర్త భవితుం నార్హతి, ముఖ్య గౌహు పాఠన కర్మాపి భవితుం నార్హతి. అతః లక్షణయా గోశబ్దః గోసదృశ వాహికం బోధయతి. గోశబ్దః గాం వాహికం పాఠయా ఇచిత్ర గోశబ్దః గోసదృశ వాహికం బోధయతి ఇతి పూర్వమేవ నిర్ధార్య అనంతరం గోసదృశ మానవకస్య అథవా గోసదృశ వాహికస్య పఠనకర్తృత్వం గోసదృశ వాహికస్య పాఠన కర్మత్వం చ నిర్ధార్య ప్రథమా విభక్తిః ద్వితీయా విభక్తిః తత్ర యోజనీయా. తథా చ గౌర్వాహికః పఠతి గాం వాహికం పాఠయ ఇత్యాదిషు ప్రాతిపదిక సంస్కార వేళాయాం ఇచ్చుక్తే ప్రథమా విభక్తి ద్వితీయా విభక్తి యోజన వేళాయామేవ గౌణార్థత్వ ప్రతీతిః అస్తీతి కృత్వా పూర్వం యదుక్తం అస్మాభిః పరినిష్ఠితస్య పదాంతరయోగే గౌణార్థత్వ ప్రతీతిః ఇతి గౌణముఖ్య పరిభాషా పదకార్యే ఏవ ప్రవర్తతే ఇత్యత్ర బీజం ఇత్యాది కథనం అసంగతం. ప్రాతిపదిక సంస్కార వేళాయామపి గౌణార్థత్వ ప్రతీతే సత్వాత్ గౌణముఖ్య పరిభాషా పదకార్యే ఏవ ప్రవర్తతే ప్రాతిపదిక కార్యే న ప్రవర్తతే తత్కాలే గౌణార్థస్య ప్రతీతే రభావాదిత్యాది కథనంచ అయుక్తం ఇతి వాక్య సంస్కార పక్షమాశ్రిత్య అత్ర శంకా వర్తతే. తత్ర ఇదం సమాధానం. ప్రయోక్త వాక్య ప్రయోక్త శ్రోతుః అర్థబోధార్థం వాక్యం ప్రయుక్తే. తత్ర ప్రయోక్త పూర్వం జానాతి చేదపి గౌః గాం ఇత్యాది పదాని గౌణార్థే మయా ప్రయుజ్యంతే ఇతి పూర్వం జానాతి చేదపి శ్రోత జ్ఞాతుం న ప్రభవతి. యతో హి శ్రోత శబ్ద ప్రయోగానంతరమేవ జ్ఞాతుం ప్రభవతి. అయం వక్తా చ ప్రాతిపదికం ప్రయోక్తుం న ప్రభవతి అపదం న ప్రయుంజీత ఇతి నిషేధాత్ అతశ్చ పూర్వం పదాని సంస్కృత్య పదాంతరేణ సంయోజ్య యదా ప్రయుంక్తే తదైవ శ్రోత జ్ఞాతుం ప్రభవతి అయం శబ్దః గౌణార్థకః ఇతి. అతః గౌణార్థ ప్రతీతే ప్రాగేవ కార్యాణి ప్రవృత్తాని ఇతి కృత్వా అనంతరం ప్రతీత జాత గౌణార్థ ప్రతీతిః పూర్వకాల ప్రవృత్త కార్యాణి నివారయితుం న ప్రభవతి. తత్ర అర్థాత్ ఏతాదృశస్థలే పదసంస్కారపక్షయేవ ఆశ్రేణీయః నతు వాక్యసంస్కారపక్షః ఇతి ఏకః గూఢాశయః. అపి చ శ్రోతుః గౌణార్థప్రతీతిరేవ గౌణముఖ్య పరిభాషా ప్రయోజిక న వక్తుః గౌణార్థ ప్రతీతిః ఇతి చ అత్ర గూఢతయా వర్తతే ఇతి అస్మాభిర్ జ్ఞాతవ్యం. అత ఏవ భాష్యకారేణాపి తత్ర తత్ర అత్వం త్వం సంపద్యతే త్వద్భవతి అమహాన్ మహాన్ భూతః మహద్భూతః ఇత్యేవం ప్రయోగః కృతః. తత్ర అత్వం ఇత్యత్ర నైసమభివ్యాహారే యుష్మశ్శబ్దః ఆరోపితం స్వార్థం బోధయతి ఆరోపితమర్థం బోధయతి నతు ముఖ్యమర్థం. ఏవం అమహాన్ ఇత్యత్ర మహత్శబ్దోపి ఆరోపిత మహత్వార్థక ఏవ. అతశ్చ గౌణార్థకత్వాత్ అత్ర అత్వం ఇత్యత్ర త్వాహౌసౌ ఇతి సూత్రేణ యుష్మశ్శబ్దే మపర్యంతస్య త్వాదేశకరణం అమహాన్ ఇత్యత్ర శాంతమహత సంయోగస్య ఇతి సూత్రేణ ఉపధా దీర్ఘకరణంచ అసంగతం స్యాత్. యతో హి భాష్యకారః ప్రయోక్త జానాత్యేవ మయా యుష్మశ్శబ్దః గౌణార్థే ప్రయుజ్యతే
महच्छब्दः गौणार्थे प्रयुज्यते इति भाष्यकारः जानात्येव, तथापि गौणार्थत्वं जानन्नपि सः त्वादेश दीर्घादिरूपकार्यं कृतवान् एतत् करणं ज्ञापयति ज्ञापयति श्रोतुः गौणार्थप्रतीतिरेव गौणमुख्यपरिभाषाप्रवृत्तौ प्रयोजिका न तु प्रयोक्तुः गौणार्थप्रतीतिः इति. अपि च प्रयोक्तुरपि गौणार्थत्वप्रतीतिः पदान्तरसमभिव्याहार अनन्तरमेव न तु ततः प्राक् इति अर्थवत्सूत्रभाष्यादपि ज्ञायते. पूर्वं पूर्वं प्रयोक्तुः गौणार्थप्रतीतिः भवतीत्यङ्गीकृत्य समाधानमुक्तम्. इदानीम् उच्यते प्रयोक्तुरपि गौणार्थत्वप्रतीतिः पदान्तरसमभिव्याहारकाले एव न तु ततः प्राक् इति अर्थवत्सूत्रभाष्यद्वारा निरूपयति. तत्र अर्थवत्सूत्रभाष्ये वार्तिककारेण एवमुक्तम्, अत्र वाक्यस्य प्रातिपदिकसंज्ञा प्राप्नोति तदर्थं प्रतिषेधो वक्तव्यः. यतोहि वाक्यस्यापि अर्थः अस्ति, अर्थवत्वात् अर्थवधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञा प्राप्नोति तदर्थं प्रतिषेधः वक्तव्यः इति. कुत्र इत्युक्ते देवदत्त गामभ्याज शुक्लां, देवदत्त गामभ्याज कृष्णाम् इत्यादि वाक्येषु प्रातिपदिकसंज्ञा प्राप्नोति तदर्थं प्रतिषेधो वक्तव्यः इत्युक्तम्. अनन्तरं वाक्ये पदार्था एव पदान्येव सन्ति, वाक्यार्थे पदार्था एव सन्ति, तदतिरिक्ततया कः अस्ति इति आशङ्क्य पदार्थाभिसम्बन्धः वाक्यात् प्रतीयते. अतः तत्र पदार्थ संसर्गरूपार्थबोधकत्वात् वाक्यस्य प्रातिपदिकसंज्ञा प्राप्नोति इति तदर्थं प्रषेधो वक्तव्यः इति निरूपणं कृतं. तत्र देवदत्तगामभ्याजशुक्लाम् इति सर्वस्मिन् वाक्ये उच्चरिते कश्चन अर्थः प्रतीयते, परन्तु देवदत्त इत्युक्ते कर्ता निर्दिष्टः, कर्म क्रियागुणौ च अनिर्दिष्टौ, गामित्युक्ते कर्मनिर्दिष्टं, कर्ता क्रियागुणौ च अनिर्दिष्टौ, अभ्याज इत्युक्ते क्रिया निर्दिष्ट, कर्तृकर्मणि गुणश्च अनिर्दिष्टः, शुक्लाम् इत्युक्ते गुणो निर्दिष्टः, कर्तृकर्मणि क्रिया च अनिर्दिष्ट. इह इदानीं देवदत्तगामभ्याज शुक्लाम् इत्युक्ते सर्वं निर्दिष्टं, देवदत्त एव कर्ता नान्यः, गौरेव कर्म नान्यत्, अभ्याजैव क्रिया नान्या, शुक्लामेव न कृष्णाम् इति. एतेषां पदानां सामान्ये वर्तमानानां यद्विशेषे अवस्थानं स वाक्यार्थः. तस्मात् वाक्यस्य अर्थवत्वात् प्रतिषेधः प्रातिपदिकसंज्ञाप्रतिषेधः कार्यः इति तत्र भाष्ये उक्तम्. एतेन किं ज्ञायते? तत्र गाम् इत्युक्ते कर्मनिर्दिष्टम् इति भाष्ये उक्तम्. केवलं गाम् इत्युक्ते कथं कर्मनिर्दिष्टं भवति? तत्र कर्मत्वं क्रियानुरूपितं खलु, क्रियासम्बन्धं विना कर्मत्वं न प्रतीयते, कर्मत्वं विना द्वितीया विभक्तिः न भवति, कथम् एवम् उक्तम् इत्युक्ते तत्र प्रयोक्ता अपि पूर्वं गाम् इति पदसंस्कारपक्षमाश्रित्य संस्करोति प्रयुङ्क्ते, अनन्तरं वाहीकं पाठय इत्यादि पदसम्बन्धं कृत्वा वाक्यं प्रयुङ्क्ते. इत्युक्ते अन्वययोग्य यत्किञ्चित् क्रियां मनसि कृत्वा गाम् इत्यस्य संस्कारः कर्तव्यः प्रयोक्ता प्रयोक्त्रापि. एवं
ದೇವದತ್ತ ಗಾಂ ಅಭ್ಯಾಜ ವಾಹೀಕ ಗೌಹು ವಾಹೀಕ ಆಗಚ್ಛತಿ ಇತ್ಯಾದಿ ಪದ ವಾಕ್ಯೇಷು ಏಕೈಕಸ್ಯಾಪಿ ಪದಸ್ಯ ತತ್ತದನ್ವಯ ಯೋಗ್ಯ ಕ್ರಿಯಾಂ ಮನಸಿ ಬುದ್ಧ್ವಾ ಪ್ರಥಮತಃ ಪದಸ್ಯೈವ ಸಂಸ್ಕಾರ ಕರ್ತವ್ಯ ಅನಂತರಂ ಪದಾಂತರ ಸಂಸರ್ಗಂ ಸಂಸಾಧ್ಯ ಯದಾ ಪಶ್ಯತಿ ತದಾ ತಸ್ಯ ಗೌಣಾರ್ಥತ್ವ ಪ್ರತೀತಿ ಭವತಿ. ಪ್ರಥಮತಯೇವ ಗೌಣಾರ್ಥಂ ಮನಸಿ ನಿಧಾಯ ಸಂಸ್ಕಾರಂ ಕರೋತೀತಿ ನ ಪೂರ್ವಂ ಕಾರಕ ಮಾತ್ರ ಪ್ರಯೋಗೇ ಯತ್ಕಿಂಚಿತ್ ಕ್ರಿಯಾಂ ಮನಸಿ ನಿಧಾಯ ಅನ್ವಯೋಗ್ಯ ಕ್ರಿಯಾಂ ಸ್ವೀಕೃತ್ಯ ಕರ್ಮತ್ವಂ ವಿಭಕ್ತಿಂಚ ಸಾಧಯತಿ ಏವಂ ಕ್ರಿಯಾ ಮಾತ್ರ ಪ್ರಯೋಗೇ ಯತ್ಕಿಂಚಿತ್ ಕರ್ತೃಕರ್ಮಾದಿ ಕಂ ಮನಸಿ ಕೃತ್ವ ಕ್ರಿಯಾಪದಂಚ ಸಂಪಾದಯತಿ ಅನಂತರಂ ತೇಷಾಂ ಸಂಬಂಧೋ ಭವತಿ. ಅತಶ್ಚ ಗಾಂ ಇತ್ಯುಕ್ತೆ ಕರ್ಮ ನಿರ್ದಿಷ್ಟಂ ಅನಂತರಂ ದೇವದತ್ತ ಗಾಮಭ್ಯಾಜ ಇತ್ಯುಕ್ತೆ ಗಾಮೇವ ಕರ್ಮ ನಾನ್ಯಃ ಇತ್ಯಾದಿ ನಿಯಮಃ ಪ್ರತೀಯತೆ ಇತ್ಯಾದಿಕಂ ಸರ್ವಂ ತದಾ ಪ್ರತಿಪಾ ಉಪಪಾದಯಿತುಂ ಶಕ್ಯತೆ ಯದಾ ಪ್ರಯೋಕ್ತಾಪಿ ಪದ ಸಂಸ್ಕಾರ ಪಕ್ಷಂ ಆಶ್ರಿತ್ಯ ಪದಂ ಸಂಸ್ಕರೋತಿ ಅನಂತರಮೇವ ಪದಾಂತರ ಸಂಬಂಧೇ ಸತಿ ಗೌಣಾರ್ಥತ್ವಂ ಪ್ರತಿಪದ್ಯತೆ ಇತಿ ಅಂಗೀಕ್ರಿಯತೆ ತದಾ ಏವ ಸರ್ವಂ ವ್ಯಾಖ್ಯಾತುಂ ಶಕ್ಯತೆ. ಅರ್ಥಾತ್ ಕಹ ಅಭಿಪ್ರಾಯಃ ಇತ್ಯುಕ್ತೆ ಪದ ಸಂಸ್ಕಾರ ಪಕ್ಷಮಾಶ್ರಿತ್ಯ ಏತಾದೃಶಾನಿ ಕಾರ್ಯಾಣಿ ಸಂಪಾದನೀಯಾನಿ. ಅತ್ರ ವಾಕ್ಯ ಸಂಸ್ಕಾರ ಪಕ್ಷಮಾಶ್ರಿತ್ಯ ದೋಷಸ್ತು ನಾಪಾದನೀಯಃ. ವ್ಯವಸ್ಥಿತಯೋಃ ದ್ವಯೋಃ ಪಕ್ಷಯೋಃ ಅನ್ಯತರ ಪಕ್ಷೇಣ ಲಕ್ಷ್ಯ ನಿರ್ವಾಹೇ ಪಕ್ಷಾಂತರೇಣ ದೋಷದಾನಂ ಅನುಚಿತಂ ಇತಿ ಹಿ ನ್ಯಾಯಃ ಇತಿ ಹಿ ಸಿದ್ಧಾಂತಃ. ಅತಶ್ಚ ಪ್ರಯೋಗಾಃ ಏವಂ ಸಂತಿ ಪ್ರಯೋಗಾನುಸಾರೇಣ ವ್ಯವಸ್ಥಾ ಅಸ್ಮಾಭಿಃ ಏವಂ ಅಥವಾ ಶಾಸ್ತ್ರೇಣ ವಾ ಕಲ್ಪನೀಯ ಭವತಿ. ಅತಃ ವಾ ಪ್ರಯೋಕ್ತುರಪಿ ನ ಕೇವಲಂ ಶ್ರೋತುಃ ಪ್ರಯೋಕ್ತುರಪಿ ವಾಕ್ಯಸ್ಥ ಪದಾನಾಂ ಸಂಸ್ಕಾರಃ ಪೃಥಗೇವ ಪದಾಂತರ ಸಂಬಂಧಂ ವಿನಾ ಏವ ಸಂಸ್ಕಾರಃ ಪ್ರವರ್ತತೆ. ಅನಂತರಮೇವ ಪದಾಂತರ ಸಂಬಂಧಃ ಅನಂತರಂ ಗೌಣಾರ್ಥತ್ವ ಪ್ರತೀತಿಃ ಇತ್ಯಾದಿಕಂ ಭವತಿ. ತಥಾ ಸತಿ ಕಿಂ ಭವತಿ ಇತ್ಯುಕ್ತೆ ಅನಂತರಂ ಪ್ರವೃತ್ತ ಗೌಣಾರ್ಥತ್ವ ಪ್ರತೀತಿಃ ಶ್ರೋತುರ್ವಾ ಭವತು ಪ್ರಯೋಕ್ತುರ್ವಾ ಭವತು ಅನಂತರಂ ಜಾಯಮಾನ ಗೌಣಾರ್ಥ ಪ್ರತೀತಿಃ ಪೂರ್ವಂ ಪ್ರವೃತ್ತ ಕಾರ್ಯಂ ಅಂತರಂಗತ್ವಾತ್ ಪೂರ್ವಂ ಪ್ರವೃತ್ತ ಕಾರ್ಯಂ ನಿವರ್ತಯಿತುಂ ನ ಪ್ರಭವತಿ ಇತಿ ಸಿದ್ಧ್ಯತಿ. ತಥಾಚ ಅರ್ಥವತ್ ಸೂತ್ರ ಭಾಷ್ಯಾನುಸಾರೇಣ ಪ್ರಯೋಕ್ತುರಪಿ ಪೂರ್ವಂ ಗೌಣಾರ್ಥ ಪ್ರತೀತಿಃ ನ ಭವತಿ ಅನಂತರಮೇವ ಇತಿ. ಅರ್ಥಾತ್ ಏತಾದೃಶ ಸ್ಥಳೇ ಪದ ಸಂಸ್ಕಾರ ಪಕ್ಷ ಏವ ಆಶ್ರಯಣೀಯಃ ನ ವಾಕ್ಯ ಸಂಸ್ಕಾರ ಪಕ್ಷ ಇತಿ ಚ ಗೂಢಾಶಯಃ ಇತಿ ಅಸ್ಮಾಭಿಃ ಅತ್ರ ಜ್ಞಾತವ್ಯಃ. ಅತ್ರ ಅನ್ಯಾ ಕಾಚಿತ್ ಶಂಕಾ ಜಾಯತೆ ಗೌರ್ವಾಹಿಕಃ ಆಗಚ್ಛತಿ ಗಾಂ ವಾಹಿಕಂ ಪಾಠಯ ಇತ್ಯಾದಿಷು ಗೌಣಾರ್ಥೇ ಗೌಣಾರ್ಥಬೋಧಕೇಷು ಗೌಣಮುಖ್ಯ ಪರಿಭಾಷಾ ದ್ವಾರಾ ಶಾಸ್ತ್ರೀಯ ಕಾರ್ಯನ್ ಅಪ್ರವರ್ತತೆ ಇತಿ. ತತ್ರ ಕಿಮಪಿ ಕಾರ್ಯ ಸಾಧನಾಯ ಶ್ರೋತುಹು ಗೌಣಾರ್ಥ ಪ್ರತೀತಿರೇವ ಗೌಣಮುಖ್ಯ ಪರಿಭಾಷಾ ಪ್ರಯೋಜಿಕ ನ ಪ್ರಯೋಕ್ತುಹು ಗೌಣಾರ್ಥ ಪ್ರತೀತಿಃ ಇತಿ ಪ್ರಯೋಕ್ತುರಪಿ ಗೌಣಾರ್ಥ ಪ್ರತೀತಿಃ ಅನಂತರಮೇವ ಭವತಿ ಇತ್ಯಾದಿ ಕಂ ಕಿಮಪಿ ಕಿಮಪಿ ಕಲ್ಪಿತಂ ಪೂರ್ವಂ ತಾದೃಶಂ ಕಿಮರ್ಥಂ. ಅನ್ಯಃ ಕಶ್ಚನ ಪ್ರಸಿದ್ಧಃ ಶ್ಲೋಕಃ ವೈಯಾಕರಣ ಲೋಕೇ ಪ್ರಸಿದ್ಧಃ ಶ್ಲೋಕಃ ದೃಶ್ಯತೆ ಅಭಿವ್ಯಕ್ತ ಪದಾರ್ಥಾಯೇ ಸ್ವತಂತ್ರ ಲೋಕವಿಶ್ರುತಾಃ ಶಾಸ್ತ್ರಾರ್ಥಸ್ತೇಷು ಕರ್ತವ್ಯಃ ಶಬ್ದೇಷು ನ ತದುಕ್ತಿಷು ಇತಿ. ಏತದನುಸಾರೇಣ ಗೌಣಾರ್ಥಕೇಷ್ವಪಿ ಶಬ್ದೇಷು
शास्त्रविहितं कार्यं प्रवर्तते. अतः मुख्यार्थेषु गौणमुख्यपरिभाषा प्रवर्तते. गौणार्थस्थले तु अनेन श्लोकेन श्लोकरूपपरिभाषया गौणार्थेष्वपि कार्यं भवति खलु इति. परन्तु अत्र समाधानम् एवम् उच्यते, अभिव्यक्तपदार्थाये स्वतन्त्रालोकविश्रुताः इति श्लोकः न अपूर्वः गौणमुख्यपरिभाषातः भिन्नः अपूर्वपरिभाषात्मको न, किन्तु गौणमुख्यन्यायसिद्धार्थ अनुवादक एव. अतः यथा गौणमुख्यन्यायः पदकार्यविषये एव प्रवर्तते न प्रातिपदिककार्ये, तथा अयं श्लोकोऽपि. अतः अभिव्यक्तपदार्थाय इति श्लोकः प्रातिपदिककार्ये अपि प्रवर्तते इत्यादिकं न चिन्तनीयम्. अस्य श्लोकस्य अर्थः कः इति किञ्चित् चिन्तयामः. तत्र स्वतन्त्राः इत्युक्ते गुणयोगादिनिमित्तकलक्षणाव्यापारं विना प्रयुज्यमानाः लोकविश्रुताः, लोके प्रयोगद्वारा प्रसिद्धिं प्राप्ताः, अत एव अभिव्यक्तपदार्थाः मुख्यार्थबोधकाः ये शब्दाः, तेषु शास्त्रार्थः कर्तव्यः. शास्त्रस्य अर्थः नाम प्रवृत्तिरूपः अर्थः कर्तव्यः. इत्युक्ते गौणलक्षणां गौणलाक्षणिकानि परित्यज्य, अप्रसिद्धसंज्ञादिकञ्च परित्यज्य, ये मुख्यार्थबोधकाश्शब्दाः सन्ति तेष्वेव शास्त्रबोधितकार्यम्. आन्महतसमानाधिकरणजातीययोः राजश्वेशुराद्यतु अग्नेस्तु स्तोमसोमः इत्यादिशास्त्रविहितकार्याणि तेष्वेव प्रवर्तन्ते. शब्देषु न तदुक्तिषु, मुख्यार्थात् भिन्न अर्थबोधकेषु इत्युक्ते गौणलाक्षणिकेषु वा प्रसिद्धसंज्ञाबोधकेषु वा शब्देषु शास्त्रार्थः न कर्तव्यः इति तस्य अर्थः. अत्र केचन तदुक्तिषु इत्यस्य अर्थम् एवमपि वर्णयन्ति, तेष्विव उक्तिः तदुक्तिः, अण्ड् प्रसिद्ध अर्थ प्रसिद्धार्थेषु यादृशशब्दः अस्ति तादृश एव शब्दः अप्रसिद्धार्थेपि वर्तते. इत्युक्ते प्रसिद्धार्थे मृगविशेषे यादृशः सिंहशब्दः अस्ति स एव सिंहशब्दः सिंहसदृशमानवकरूपार्थेपि अस्ति. इदानीं तदुक्तिः तेष्विव मुख्यार्थेष्विव विद्यमाना उक्तिः नाम गौणार्थबोधिका. इदानीं गौणार्थबोधिका शब्दव्यक्तिः, तेषु शास्त्रार्थः न कर्तव्यः इति अन्ततो गत्वा अयमेव अर्थः गौणमुख्यपरिभाषया यः अर्थः बोधितः स एव अर्थः अनया अनेन श्लोकेनापि बोधितः इति ज्ञातव्यम्. अतः एषा अयं श्लोकरूपः अपूर्वमर्थं बोधयति इति नैव मन्तव्यम्. गौणमुख्यन्यायस्य प्रातिपदिककार्य अविषयत्वं मुनित्रयसम्मतम्. अर्थात् गौणमुख्यन्यायः पदकार्यमात्रविषयकः न तु प्रातिपदिककार्यविषयकः इत्यत्र मुनित्रयसम्मतिरस्ति. कथम् इति चिन्तयामः. इदानीं पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति एकं सूत्रमस्ति. तत्र पूर्वपरादिशब्दानां सर्वनामसंज्ञा भवति असंज्ञायां, संज्ञायां तु सर्वनामसंज्ञा न भवति इत्यर्थः. तत्र यदि पूर्वशब्दः कस्मिंश्चित् व्यक्तिविशेषे संज्ञारूपतया प्रयुक्तः तदा पूर्वशब्दः
व्यक्ति विशेष मात्र बोधको भवति तदा सर्वनाम संज्ञा प्रयुक्त कार्य सर्वनाम संज्ञा वारणार्थं तत्प्रयुक्त कार्यवारणार्थं च पाणिनिना असंज्ञायाम् इति सूत्रे निविष्टम्। एवं सर्वादीनि सर्वनामानि इति सूत्रे भगवता कात्यायनेनापि संज्ञोपसर्जन प्रतिषेधः इति वार्तिकं कृतं। यदा सर्वादिशब्दाः संज्ञाभूताः व्यक्तिविशेष संज्ञाभूताः तदा सर्वनाम संज्ञा न भवति इति प्रतिषेधो वक्तव्यः इति वार्तिकम् आरब्धम्। इदानीं सर्वशब्दः यदा अथवा न केवलं सर्वशब्दः सर्वादिगणे पठिताः सर्वेपि यदा व्यक्तिविशेषे संज्ञारूपेण निवेश्यन्ते तदा व्यक्तिविशेषमात्रबोधकाः भवन्ति। यदा तदा अप्रसिद्धसंज्ञासदृशो भवति। यदा दशरथेन कृता रामसंज्ञा स्वपुत्रस्य राम इति संज्ञा कृता सैव संज्ञा आधुनिके पुरुषविशेषे संज्ञात्वेन यदा विनियुज्यते तदा अप्रसिद्धसंज्ञा भवति। तद्वत् सर्वादिसंज्ञाः अपि व्यक्तिविशेषे प्रयुक्ताश्चेत् अप्रसिद्धसंज्ञाः भवन्ति, व्यक्तिविशेषमात्रबोधका भवन्ति। तत्र सर्वनामसंज्ञा वारणार्थं कात्यायनेन संज्ञोपसर्जनप्रतिषेधः इति वार्तिकम् आरब्धम्। अत एव सर्वो नाम कश्चित् तस्मै सर्वाय देहि इत्येव, न तु सर्वस्मै देहि इति। इदं सर्वमपि भगवता पतञ्जलिना निराकृतं सर्वनामानि इति महासंज्ञाकरणसामर्थ्यात् अयम् अर्थः लभ्यते। तदर्थम् एतादृशप्रयत्नवार्तिककरणरूपम् असंज्ञायाम् इति पदनिवेशनरूपं पदनिवेशनरूपः प्रयत्नः न कार्यः इति तेषाम् अभिप्रायः। इत्युक्ते सर्वादीनि सर्वनामानि इत्युक्ते सर्वनाम इति महती संज्ञा कृता, महत्याः संज्ञायाः करणे प्रयोजनम् अन्वर्थसंज्ञा आश्रयणं, सर्वेषां नामानि सर्वनामानि, स्वीयसर्वार्थबोधकानामेव सर्वनामसंज्ञा भवति। यदा व्यक्तिविशेषे संज्ञात्वेन नियुज्यन्ते विनिवेश्यन्ते तदा केवलं व्यक्तिविशेषमात्रबोधकत्वात् स्वीयसर्वार्थबोधकत्व अभावात् सर्वनामसंज्ञा न भवति इति कृत्वा अत्र दोषो न भवति इति भाष्यकारस्य पतञ्जलेः आशयः। इदानीं सर्वनामसंज्ञा प्रातिपदिककार्यम्। सर्वनामसंज्ञाप्रयुक्तस्मै प्रभृतिकार्याण्यपि प्रातिपदिककार्याण्येव, प्रातिपदिकप्रकृतिकप्रत्ययनिमित्तकत्वात्। ततश्च अत्र प्रातिपदिककार्ये अपि यदि गौणमुख्यपरिभाषा प्रवर्तेत तदा पूर्वोक्तस्थलेषु गौणमुख्यपरिभाषया एव सर्वनामसंज्ञा वारणं भवति इति कृत्वा तत्र पाणिनिना असंज्ञायाम् इति करणं, वार्तिककारेण संज्ञोपसर्जनप्रतिषेधः इति निषेधकरणं, पतञ्जलिना सर्वनामेति महासंज्ञाकरणसामर्थ्यात् अन्वर्थतामाश्रित्य दोषवारणम्, एतादृशप्रयासः सर्वोऽपि विफलः स्यात्। अयं प्रयासः किं बोधयति इत्युक्ते प्रातिपदिककार्ये गौणमुख्यपरिभाषा न प्रवर्तते। अतः ये पूर्वोक्तस्थलेषु गौणमुख्यपरिभाषायाः अप्रवर्तनात् तत्र सर्वनामसंज्ञा वारणाय पाणिनिना कात्यायनेन पतञ्जलिना च कृतः प्रयासः सफलो भवति इति सिध्यति। अतश्च एतत् अनुसारेणापि ज्ञायते गौणमुख्यपरिभाषा पदकार्ये एव प्रवर्तते, न तु प्रातिपदिककार्ये इति। एतावत्पर्यन्तं गौणमुख्यपरिभाषा पदकार्ये प्रवर्तते।
न प्रातिपदिककार्ये इत्यादिकं बहुधा स्थापितं। परन्तु एवं कथने ओत्सूत्रभाष्येण सह विरोध इव भाति। कथमिति चेत् तत्र गौर्वाहीकः गां पाठय इत्यादौ गौणार्थप्रतीतिरस्तीति कृत्वा गौणमुख्यन्यायप्रवृत्त्या गोतोणित् इति नित्वप्रयुक्तवृद्धेः ओत् औतोंशसोः इति सूत्रेण आत्वस्य च प्रवृत्तिः न भवति इत्याशङ्क्य तत्र समाधानम् एवमुक्तम्। अर्थाश्रये एतदेवं भवति, शब्दाश्रये च वृद्ध्यात्वे इति समाधानं कृतं। तत्र अर्थाश्रये कार्ये गौणमुख्यपरिभाषा प्रवर्तते, परन्तु वृद्ध्यात्वे तु शब्दाश्रये, अतः अत्र गौणमुख्यपरिभाषा न प्रवर्तते इति अर्थः प्रतीयते। इदानीं भवद्भिः पदकार्ये प्रवर्तते, प्रातिपदिककार्ये न प्रवर्तते इति यदुक्तं तत् अस्मात् न प्रतीयते, अनेन सह विरुद्धमिव प्रतीयते इति शङ्का। तत्र समाधानम् एवम्, अर्थाश्रये एतदेवं भवति, शब्दाश्रये च वृद्ध्यात्वे इत्यस्य अर्थः एवम् अस्माभिः वर्णनीयः, व्याख्यातृभिः वर्णितश्च। अर्थाश्रये इत्युक्ते लौकिक अर्थवत्वयोग्यपदाश्रये एष न्यायः। लौकिकार्थवत्वयोग्यं पदमेव भवति, तादृशपदाश्रयकार्ये गौणमुख्यन्यायः प्रवर्तते। शब्दाश्रये च वृद्ध्यात्वे इत्यस्य लौकिकार्थवत्वरहितशब्दाश्रये इत्युक्ते प्रातिपदिकाश्रये, प्रातिपदिकस्य लोके प्रयोगः नास्ति इति कृत्वा लौकिकार्थवत्वयोग्यता नास्ति, लौकिकार्थवत्वयोग्यतारहितप्रातिपदिकरूपशब्दाश्रये एते वृद्ध्यात्वे इत्युक्ते प्रातिपदिकाश्रये इत्येव अर्थः। अतः पूर्वोक्तसिद्धान्तेन साकम् ओत्सूत्रभाष्येण साकं विरोधः कोऽपि नास्ति। परन्तु अत्र काचन शङ्का भवेत्, यत्र अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा प्रवर्तते, तत्रैव गौणमुख्यपरिभाषा प्रवर्तते। अर्थवत्परिभाषा अर्थवत्येव शास्त्रीयकार्यं भवति इति बोधयति, इयं परिभाषा च मुख्यार्थकशब्दे एव कार्यं भवति इति बोधयति, अतः उभयोः समानविषयत्वमस्ति। परन्तु अर्थवत्परिभाषा विशिष्टरूपोपादाने एव प्रवर्तते इति च तत्र निरूपितमस्ति। परन्तु औतोंशसोः इति सूत्रे आ ओतः इति तत्र ओतः इत्येव वर्तते, तत्र विशिष्टरूपोपादानं नास्ति, अतः तत्र औतोंशसोः इति सूत्रोदाहरणे विषये गां पाठय इत्यादौ गौणमुख्यपरिभाषायाः प्रवृत्ति कथनं कथं सङ्गच्छते इति शङ्का वर्तते। परन्तु अत्र औतोंशसोः इति सूत्रे वार्तिककारेण न्यासान्तरं प्रदर्शितम्, आ गोतः अंशसोः इति। तत्र गोतः गोशब्दात् अंशसोः परयोः पूर्वप्रयोः स्थाने आकारादेशो भवति इति तस्य अर्थः। एवं गोतः इति करणात् गोशब्दस्थले एव इदं सूत्रं प्रवर्तते। अचिनवम् इत्यादि तियन्तस्थले अचिनो अम् इत्यत्र इयं इदं सूत्रं न प्रवर्तते, अन्यथा तु अचिनो अम् इत्यत्रापि ओकारस्य अम्परत्वात् औतोंशसोः इति सूत्रं प्रवर्तेत इति शङ्का वर्तते। तत् शङ्का वारणाय वार्तिककृतः आ गोतः अंशसोः इति न्यासान्तरं कृतम्। इदानीं तत् न्यासरीत्या गोतः इति विशिष्टरूपोपादानम् अस्ति इति
तत्र अर्थवत् ग्रहण परिभाषा प्रवर्तते तत् तत् संबंधात् एतादृश औतोंशसोः इति न्यासेपि अर्थवत् ग्रहण परिभाषा गोतो गौणमुख्य परिभाषा च प्रवर्तते इति स्वीकार्यम्। अन्यथा तु फलभेदः स्यात् इति अभिप्रायेण अतः गाम पाठया इत्यादौ औतोंशसोः इत्यत्रापि गौणमुख्य परिभाषा प्रवर्तनं संचारणं न दोषाय भवति युक्तमेव इति एतद् ग्रन्थस्य सारांशः। एतावत् पर्यन्तं गौणमुख्य परिभाषायाः द्वितीय पाठे अन्ये केचन अंशाः पूर्वपाठ सम्बद्धाः पूर्वपाठे कथञ्चित् प्रतिपादिता अपि पुनः विस्तरेण अत्रापि विशिष्य पाठिताः इति कृत्वा अयं पाठः पूर्वपाठश्च उभौ मिलित्वा गौणमुख्यपरिभाषायाः विषयं सम्यक् बोधयतः इति भावयामि। शम्।